ॐ श्रीमन्महागणपतये नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। आनो भद्राः कृतावो यन्तु विश्वतो दब्धासो अपारीतास उद्भिदाः। देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे। देवानां भद्रासु मतिर्रुजूयतान् देवानाग्रातिरभिनो निवर्तताम्। देवानाग्सख्यमुपासेति मा वयं देवानायुः प्रतीरन्तु जीवसे। तान् पूर्वाया निविदाहुमहे वयं भगं मित्रमदितिं दक्षामश्रिधम्। अर्यमणं वरुणग् सोमामश्विना सरस्वती नः सुभगामयस्करत्। तन्नो वातो मयो भुवातु भेषजं तन्माता पृथिवी तत्पिताद्यौः। तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुदन्धिष्ण्यायुवम्। तमीशानञ्जगातस्तस्थुषस्पतिं धियञ्जिन्वमवासे हुमहे वयम्। पूषानो यथा वेद सामसद्वृधे रक्षिता पायुरदब्धस्वस्तये। स्वस्ति न इन्द्रो वृद्धश्रावाः स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। पृषादश्वा मरुतः पृश्नीमातरः शुभं यावानो विदधेषु जग्मायः। अग्निजिह्वामनावः सूराचक्षसो विश्वे नो देवा अवसागामन्निह। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवाग्गाशस्तनूभिर्व्याशेम देवहितं यदायुः। शतमिन्नु शरदो अन्ति देवा यत्रा नश्चक्राजरसन्तनूनाम्। पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषदायुर्गन्तोः। अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः। विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। हरिः ॐ।